इदं तु त्रिषु लोकेषु महज्ञानं प्रतिष्ठितं विस्तरैश्च समासैश्च धार्यते यद्विजातिभिः अलङ्कृतं शुभैः शब्दैः समर्यैर्दिव्यमानुषैः छन्दो वृत्तैश्च विविधैरन्वितं विदुषां प्रियं निष्प्रभेऽस्मिन्निरालोके सर्वतस्तमसावृते बृहदण्डमभूदेकं प्रजानां बीजमक्षयं युगस्यादौ निमित्तन्तं महादिव्यं प्रचक्षते यस्मिंस्तच्छ्रयते सत्यं ज्योतिर्ब्रह्मसनातनम् अद्भुतं चाप्यचिन्त्यं च सर्वत्र समताङ्गतम् अव्यक्तं कारणं सूक्ष्म्यं यत्तत्सदात्मकम् यस्मात् पितामहो यज्ञे प्रभुरेकः प्रजापतिः ब्रह्मा सूरगुरुस्थाणुर्मनुः कः परमेष्ठ्यतः प्राचेतसस्तथा दक्षो दक्षपुत्राश्च सप्त ये